श्रीमद् वाल्मीकि रामायणं सुन्दरकाण्डं सर्गं 26 षड्विंशः सर्गः प्रशक्ताश्रुमुगीत्येवं ब्रुवन्ती जनकात्मजा अधोमुखमुखी बाला विलप्तुम् उपचक्रमे उन्मत्तेव प्रमत्तेव भ्रान्तचित्तेव शोचति उपावृत्ता किशोरीव विवेष्टन्ती महीतले राघवस्य प्रमत्तस्य रक्षसा कामरूपिणा रावणेन प्रमत्याहम् आनीता क्रोशती बलात् राक्षसी वशमापन्ना भर्त्स्यमाना सदारुणम् चिन्तयन्ती सुदुष्कार्ता नाहं जीवितुमुत्सहे न हि मे जीवितैरर्थो नैवर्तैर्न च भूषणैः वसन्त्या राक्षसी मध्ये विना रामं महारथम् अश्मसारमिदं नूनम् अथवाप्यजरामरम् हृदयं मम येनेदं न दुःखेनावशीर्यते दिङ्माम् अनार्यमसितं याहं तेन विना कृता मुहूर्तमपि रक्षामि जीवितं पापजीविता का च मे जीविते श्रद्धा सुखे वातं प्रिया विना भर्तारं सागरान्ताय वसुधायाः प्रियं वतं भित्यतां भक्ष्यतां वापि शरीरं विसृजाम्यहं न चाप्यहं चिरं दुःखं सहेयं प्रियवर्जिता चरणेनापि सव्येन न स्पृशेयं निशाचरं रावणं किं पुनरहं कामयेयं विगर्हितं प्रत्याख्यातं न जानाति नात्मानं नात्मनः यो नृशंसस्वभावेन मां प्रार्थयितुमिच्छति छिन्ना भिन्ना विभक्ता वा दीप्ते वाक्नौ प्रदीपिता रावणं नोपतिष्ठेयं किं प्रलापेन वश्चिरं क्यादप्राज्ञकृतज्ञश्च सानुक्रोशश्च राघवः सद्वृत्तो निरनुक्रोशः शङ्गे मद्वाक्यसंशयात् राक्षसानां सहस्राणि जनस्थाने चतुर्दश येनैकेन निरस्तानि समां किं नाभिपद्यते निरुद्धारावणेनाहम् अल्पवीर्येण रक्षसा समर्थः खलु मे भर्ता रावणं हन्तुमाहवे विराधो दण्डकारण्ये येन राक्षसपुङ्गवः रणे रामेण निहतः समां किं नाभिपद्यते कामं मध्ये समुद्रस्य लङ्केयं दुष्प्रदर्शना न तु राघवबाणानां गतिरोधीह विद्यते किं तु तत्कारणं येन रामो दृष्टपराक्रमः रक्षसापहृतां भार्याम् इष्टां नाभ्यवपद्यते इहस्तां मां न जानीते शङ्गे लक्ष्मणपूर्वजः जानन्नपि हि तेजस्वी दर्शनं मर्शयिष्यति हृतेति योधि गत्वा मां राघवस्य निवेदयेत् गृत्रराजोऽपि सरणे रावणेन निपातितः कृतं कर्म महत्तेन
मां तताभ्यवपद्यते तिष्ठता रावणद्वन्द्वे वृद्धेनापि जडायुषा यदि मामिह जानीयात् वर्तमानां स राघवः अद्य बाणैरभिक्रुद्धः कुर्याल्लोकम् अराक्षसं विदमे च पुरीं लङ्कां शोषयेच्च महोदधिं रावणस्य च नीचस्य कृत्तिं नाम च नाशयेत् ततो निहतनाथानां राक्षसीनां गृहे गृहे यथाहमेव रुदति तथा भूयो न संशयः अन्विष्य रक्षसां लङ्कां कुर्याद्रामः स लक्ष्मणः न हि ताभ्यां रिपुर्दृष्टो मुहूर्तमपि जीवति चिताधूमाकुलपदा गृत्रमण्डलसंकुला अचिरेण तु लङ्केयं श्मशानसदृशी भवेत् अचिरेणैव कालेन प्राप्स्याम्येव मनोरथं दुष्प्रस्थानोऽयमाख्याति सर्वेषां वो विपर्ययम् यादृशानीह दृश्यन्ते लङ्कायाम् अशुभानि वै अचिरेणैव कालेन भविष्यति हतप्रभा नूनं लङ्का हते पापे रावणे राक्षसादमे सोषं यास्यति दुर्दर्शा प्रमदा विधवायता पुण्योत्सवसमुत्था च नष्टभर्त्री स राक्षसी भविष्यति पुरी लङ्का नष्टभर्त्री यताङ्गना नूनं राक्षसकन्यानां रुदन्तीनां गृहे गृहे श्रोष्यामि न चिरादेव दुःखार्तानाम् इह ध्वनिम् सान्धकारा हतत्योता हतराक्षसपुङ्गवा भविष्यति पुरी लङ्का निर्दग्धा रामसायकैः यदि नाम स शूरो मां रामो रक्तान्तलोचनः जानीयाद्वर्तमानां हि रावणस्य निवेशने अनेन तु नृशंसेन रावणेनादमेन मे समयो यस्तु निर्दिष्टस्तस्य कालोऽयमागतः स च मे विहितो मृत्युः अस्मिन् दुष्टेन वर्तते अकार्यं येन जानन्ति नैरुद्धाः पापकारिणः अधर्मात् तु महोत्पातो भविष्यति हि साम्प्रतम् नैते धर्मं विजानन्ति राक्षसाः पिशिताशिनाः ध्रुवं मां प्रातराशार्थे राक्षसः कल्पयिष्यति साहं कथं करिष्यामि तं विना प्रियदर्शनं रामं रक्तान्तनयनम् अपश्यन्ति सुदुष्किता यदि कश्चित् प्रताता मे विषस्याद् भवेद्दिहे क्षिप्रं वैवस्वतं देवं पश्येयं पतिना विना नाजानाज्जीवितं रामस् समां लक्ष्मणपूर्वजः जानन्तौ तौ न कुर्यातां नोर्व्यां हि मम मार्गणम् नूनं ममैव शोकेन स वीरो लक्ष्मणाग्रजः देवलोकमितो यातस्त्यक्त्वा देहं महीतले धन्याद्देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये नाथं
रामं राजीवलोचनम् अथवा न हि तस्यार्थो धर्मकामस्य धीमतः मया रामस्य राजर्षेः भार्यया परमात्मनः दृश्यमाने भवेत् प्रीतिः सौहृदं नास्त्यपश्यतः नाशयन्ति कृतघ्नास्तु न रामो नाशयिष्यति किं नु मे न गुणाः केचित् किं वा वाक्यक्षयो मम याहं सीदामि रामेण हीना मुख्येन भामिनी श्रेयो मे जीवितान्मर्तुं विहीनाया महात्मनः रामादक्लिष्टचारित्रात् शूराः शत्रुनिबर्हनात् अथवान्यस्तशस्त्रौ तौ वने मूलफलाशिनौ भ्रातरौ हि नरश्रेष्ठौ संवृत्तौ वनगोचरौ अथवा राक्षसेन्द्रेण रावणेन दुरात्मना छद्मना साधितौ शूरौ भ्रातरौ रामलक्ष्मणौ साहमेवं गते काले भर्तुमिच्छामि सर्वथा न च मे विहितो मृत्युरस्मिन् दुःखेऽपि वर्तति धन्याः खलु महात्मानो मुनयस्त्यक्तकिल्पिषाः चितात्मानो महाभागा येषां नस्तः प्रिया प्रिये प्रियान्न सम्भवेत् दुःखम् अप्रियादधिकं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनां साहं त्यक्ता प्रियेणैव रामेण विदितात्मना प्राणां त्यक्ष्यामि पापस्य रावणस्य कथावशम् इति श्रीमद् रामायणे सुन्दरकाण्डे 26 सर्गः।